श्री गणेशाय नमः। ओमस्य श्रीराम रक्षा स्तोत्र महामंत्रस्य उदकर्षित ऋषिः श्री सीतारामचंद्रो देवता अनुष्टुप् छन्दः सीता शक्तिः श्रीमन् हनुमान कीलकम् श्री रामचंद्र प्रीत्यर्थे श्रीराम रक्षा स्तोत्र जपे विनियोगः। अथ ध्यानं ध्यायेदाजान्वामृतशरतं संवत्स पद्मासनस्थम् पीतं वासो वसानं नवकमलदलस्फटिविप्रं प्रसन्नं रामं कारुण्यसीतां खगमनमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तन्दलतमरुजटामण्डलं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसं महाभागतनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं काशपुण्यकुलं बालापाणिं नक्तं शरान्तकं कलिलया विभद्रातुं मावेत्भूतमजोविदुं रामरक्षां पठेत्प्राज्ञप्रापद्भिः सर्वकामदां शिरो मे राघवपातु बालं दशरथात्मजा कौसल्येया दशौवातु विश्वामित्रप्रियस्तुति प्राणं पातु मखत्रादा मुखं सौमित्रोत्सदा सिंहावुद्यान पातु कंठं भरतवन्दितः कंदो दिव्यायुधः पातु भुजो भग्नेशकान्मुखः करौ सीतापतिः पातु हृदये ज्ञामदन्यजित् मध्यं पातु खरत्वंसी नाभिं जाम्बोदाश्रयः सुग्रीवे शक्तिः पातु शक्तिनी हनुमत् प्रभु उरु रघुतमः पातु रक्षकुलविनाशकृत् जाह्नवी शेतकृत् पातु जम्बे दशमुखान्तकः बांधव विभीषण निष्ठितः पातु रामखिलं वपुः एतां रामबलोपेतां रक्षायस्य कृते पठेत् प्रचरायस्य पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिणश्चन्द्रचारिणः न द्रष्टुमवियक्तास्य रक्षितं रामनामभिः रामेति रामं भद्रेति रामचन्द्रेति वस्मनन् नरो न लिप्यते पापे मृत्युं मुक्तिं च विन्दति जगच्चैत्रेकमन्त्रेण रामनाम्नाभिरक्षितं लोकन्तो धारयेत् तस्य करस्थः सर्वसिद्धयः वज्रपञ्चरनाम्यदयो रामवचं स्मरेत् अव्याहताग्निः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्राप्तप्रबुद्धवगतकौशिकः आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामः श्रीलोकानां रामः श्रीमान् सनः प्रभुः तरुणौरोह सम्पन्नो सुकुमारो महाबलो पुण्डरीकशालाक्षो श्रीकृष्णाजिनम्बरो तन्मूलाशिनो दाण्डो तापसो ब्रह्मचारिणो पुत्रो दशरथस्येतो भ्रातरो रामलक्ष्मणो शरण्यो सर्वसत्त्वानां श्रेष्ठो सर्वधर्मस्मतां रक्षकुलनिहन्तारो त्रायेतान्नो रघुत्तमो आत्मविद्यधनुषा विशुद्धशवक्षया तदनिशङ्गसंगिनो रक्षणाय मम रामलक्ष्मणा भद्रतपति सदैव गच्छतां कर्णद्वक्रोचिसंगी चापबाणधरो युवा गच्छन्मनोरथान्नश्च रामः पातु स लक्ष्मणः रामो दाशरथिशूरो लक्ष्मणानुचरो बलि दागस्थः पुरुषः पूर्णः कौसल्ययो रघुत्तमः वेदान्तवेद्यो यज्ञेश पुराण पुरुषोत्तमः जानकी वल्लभः श्रीमान् प्रमेयवरः विक्रमः इत्येतानि च पन्नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दूर्वादलश्यामं अवासकं सुवन्दिनामभिवृद्धिर्यन्ते संसारिणो नराः रामलक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं कर्णानवं गुणनिधिं विप्रप्रियन्दामिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तिमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणादिं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम वरदाग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं राम राम
श्रीरामचंद्र चरणौ मनसा स्मरामि श्रीरामचंद्र चरणौ वचसा नमामि श्रीरामचंद्र चरणौ शिरसा नमामि श्रीरामचंद्र चरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचंद्र स्वामी रामो मत्सखा रामचंद्र सर्वस्वं मे रामचंद्रो दयालु नन्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं नाथं कल्याणरूपं करुणाकरं श्रीराम चन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजमानयुतमत्वं श्रीराम दूतं शरणं प्रपद्ये पूजन्तं राम नाम्याति मधुरं मधुराक्षरम् आरुह्य कविता शाखा वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं तर्जनं देवीजानां अर्जनं सुखदं पदं तर्जनीयाः दूतानां राम रामेति गर्जनं रामो राजमुनिस्वरा विजयते रामं रमेशं भज रामेणाभिहता निशाचरचमो रामाय तस्मै नमः रामन्नसि परायणं परतरं नामस्तदा सोऽस्म्यहं रामे चित्तलयस्तदा भवतु मे भो राम मां श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नामवदानने श्रीबुधकौशकमुनिविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णम्।